सामासिकं भुवनत्रयं वन्दे सर्वेश्वरीं देवीं महाश्रीसिद्धमातृकां यदक्षरमहासूत्रप्रोतमे तज्जलत्रयं ब्रह्माण्डादिकटाहान्तं तां वन्दे सिद्धमातृकां यदेकादशमाधारं बीजं कोणत्रयोद्भवं ब्रह्माण्डादिकटाहान्तं जगदत्यापि दृश्यते अकचादिगतोन्नद्धपयशाक्षरवर्गिणीं ज्येष्ठाग्रबाहुपादाग्रमध्यस्वान्तर्निवासिनीं तामीकाराक्षरोद्धारां सारात् सारां परापरां प्रणमामि महादेवीं परमानन्दरूपिणीम् अद्यापि यस्या जानन्ति न मनागपि देवताः केयं तस्मात्मकेनेति स्वरूपा रूपभावना वन्दे तामहमक्षय्यां शकाराक्षररूपिणीं देवीं पुलकलोल्लासप्रोलसन्तीं परां शिवां वर्गानुक्रमयोगेन यस्यां मात्रष्टकं स्थितं वन्दे तामष्टवर्गोत्तमहासिद्ध्यष्टकेश्वरीं कामपूर्णजगाराख्य श्रीपीठान्तर्निवासिनीं चतुराज्ञाघोषभूतां नौमि श्रीत्रिपुरामहम् इति द्वादशभिश्लोकैः स्तवनं सर्वसिद्धिकृत् देव्या स्वखण्डरूपाय स्तवनं तव